सर्वेभ्यो नमस्कारः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणनिगमगम्यं चादिमादित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि। व्योमनाथस्तमोभेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। व्योमनाथः। व्योम आकाशः, व्योम्नः नाथः आकाशस्य स्वामी। आकाशे राजते किल सूर्यः। आकाशकर्ता परमात्मा इत्यपि अर्थः। परमात्मा तामसाहङ्काररूपेण आकाशस्रष्टा इति व्याख्यासु। भागवते श्लोकोऽस्ति तामसादपि भूतातेर्विकुर्वाणादभून्नभः तस्य मात्रा गुणः शब्दो लिङ्गं यत् द्रष्टृदृश्ययोः। विकुर्वाणात् तामसात् तामसाहङ्कारात् नभः तस्य मात्रा गुणः शब्दः अभूत् इति। पुरुषः प्रकृतिः, प्रकृतेः महत्तत्वं महत्तत्वतः अहङ्कारः पुनः तामसाहङ्कारात् पञ्चतन्मात्राणि पञ्चमहाभूतानि च अजायन्त इति शास्त्रेषु। तस्माद् वा एतस्मात् आत्मन आकाशसम्भूतः आकाशाद् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी इति तैत्तिरीयोपनिषदि। आत्मनः आकाशः सम्भूतः अतः आकाशस्रष्टा परमात्मा इत्यर्थे व्योमनाथः। व्योमनाथाय नमः। तमोभेदी तमः अंधकारं भिनत्तीति नाशयतीति तमोभेदी। तमोभेदिन् शब्दः। तिमिरोन्मथनः इति नाम वयं पूर्वं ज्ञातवन्तः। तस्यैव पर्यायः तमोभेदी। भक्तानां तमोगुणं भिनत्तीति वा तमोभेदी। अज्ञाननाशकः। राहोः पर्यायः तमः इति। अतः तमः राहुं भेत्तुं शीलमस्य अस्ति इति तमोभेदी। राहु विध्वंसकः। अमरकोशे सूर्यस्य तमिस्रहन् तमोपः तमोनुद् इत्यादीनि नामानि समानार्थकानि सन्ति। तमोभेदिने नमः। ऋग्यजुस्सामपारगः। पारं परतीरं पारं गच्छतीति पारगः पारङ्गतः। ऋग्यजुस्साम्नां पारं गच्छतीति ऋग्यजुस्सामपारगः। वेदेषु प्रवीणः इति अगाध पाण्डित्यं सूचयति। सकलवेदपर्यवसानभूमिः इत्यपि अर्थः। सकलानां वेदानां पर्यवसानस्थानं तत् परमतत्त्वम्। वेदैश्च सर्वैरहमेव वेद्यः इति गीतायां। ऋगादीनां पारः तत्तदुपनिषत् तद्गतः तदेक प्रतिपाद्यः परब्रह्म। ऋग्भिः पूर्वाह्ने दिवि देव ईयते यजुर्वेदे तिष्ठति मध्ये अहनः सामवेदेन अस्तमये महीयते वेदैरशून्यस्त्रिभिरेति सूर्यः इति श्रुतेः। ऋग्यजुस्सामपारगाय नमः। घनवृष्टिः घना अधिका सम्पूर्णा वृष्टिः यस्मात् सः घना वृष्टिः।
अग्नौ प्रास्ताहुतिः सम्यगादित्यमुपतिष्ठते आदित्यात् जायते वृष्टिः वृष्टेरन्नं ततः प्रजाः इति स्मृतेः। सकलकर्म फलरूपा वृष्टिः यस्मात् सः इत्यपि व्याख्यासु। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च इति गीताया। फलमत उपपत्तेः इति ब्रह्मसूत्रम् इत्यादि प्रमाणमपि व्याख्यानेषु दत्तमस्ति। घनवृष्टये नमः। अपां मित्रः। वृष्टेः कारणम् आदित्यः इत्यस्मात् आदित्यः अपां मित्रः, जलानाम् उत्पादकः। महार्णवशायी इति वा। सागरशयनः नारायणः। नारा जलम् अयनं स्थानम् अस्य। प्रलयकाले आवरणोदके शेते भगवान्। अपां सात्विकानां मित्रः इति वा। चैतन्यदानेन उपकर्ता। चैतन्यप्रदानेन सज्जनानां मित्रवत् उपकारं करोति इति। मित्रः इति पुल्लिङ्गत्वम् आर्षमिति आचार्यमतम्। अपां मित्राय नमः। विन्ध्यवीथीप्लवङ्गमः। विन्ध्यः पर्वतविशेषः। वीथी मार्गः वर्त्म। प्लवङ्गमः प्लवं यथा तथा गच्छतीति। उत्प्लुत्य गमनं यथा शशादीनाम्। अत एव वानरस्य मण्डूकस्य च नाम प्लवङ्गमः इति। विन्ध्यवीथीप्लवङ्गमः इति एकपदत्वेन पाठः अस्ति। विन्ध्यवीथी प्लवङ्गमः इति पृथक्त्वेन अपि पाठः अस्ति। विन्ध्यम् इत्यस्य गहनं दुर्गम् इत्यर्थः उच्यते। तथा चेत् विन्ध्ये दुर्गे ब्रह्मनाडीमार्गे प्लवङ्गमः शीघ्रगन्ता। विन्ध्यवत् दुर्गमायां वीथ्यां सुषुम्नामार्गे प्लवं शीघ्रं गमयति इति। विन्ध्यवीथीप्लवङ्गमः कुण्डलिनी इव मुक्तप्रापकः ज्ञानप्रापकः इत्यर्थः। किञ्च विन्ध्यवीथी गगनमार्गः। तेन मार्गेण शीघ्रगन्ता आकाशमार्गेण शीघ्रं गच्छति इति आदित्यः। अपि च अगस्त्यमुनिना दक्षिणभागे सम्पादितेन मार्गेण विन्ध्यवीथ्या द्रुतगमनः सूर्यः इत्यपि अर्थः। कथमुच्यते अगस्त्यमुनिना सम्पादितेन मार्गेण इति? महाभारते वनपर्वणि अगस्त्योपाख्याने अयं प्रसङ्गोऽस्ति। श्लोकार्थं संक्षेपेण वयं जानीमः। एकदा विन्ध्यपर्वतः सूर्यम् अब्रवीत्, हे भास्कर, यथा त्वं नित्यशः मेरुपर्वतस्य प्रदक्षिणं करोषि तथा मम अपि प्रदक्षिणं कुरु इति। सूर्यः तन्न अङ्गीकृतवान्। तदा क्रोधात् सहसा प्रवृद्धः विन्ध्याचलः सूर्यचन्द्रमसोः मार्गं नक्षत्राणां गतिं च वृणोति। प्रवृद्धः सन् सूर्यस्य गतिं रुद्धवान् इति। विन्ध्यं ततः निवारयितुं देवाः अगस्त्यमहर्षिं प्रार्थितवन्तः। अगस्त्यः विन्ध्यम् उपागम्य इदम् उक्तवान्, कार्यवशात् मया दक्षिणं गन्तव्यं, तदर्थं मार्गं देहि इति। पर्वतः कुञ्चितः भूत्वा गमनार्थं मार्गं दत्तवान्। इदमपि महर्षिः उक्तवान्, यावदागमनं मह्यं तावत् त्वं प्रतिपालय, निवृत्ते मयि शैलेन्द्र ततो वर्धस्व कामतः। मम
प्रत्यागमन अनन्तरमेव पुनः वर्धस्व इति। अगस्त्यमहर्षिः तु दक्षिणदेशान् गत्वा पुनः न प्रत्यागतवानेव, तत्रैव उषितवान्। विन्ध्यः सत्यसन्धः स्वस्य प्रतिज्ञां पालयितुं कुञ्चिताङ्गः सन् न वर्धते स्म। तदारभ्य अगस्त्यमुनिना दक्षिणमार्गे सम्पादितेन विन्ध्यमार्गेण सूर्यः स्वैरं सञ्चरितुम् आरब्धवान्। विन्ध्यवीथि प्लवङ्गमः इति पृथक्त्वेन नाम भवितुमर्हति इति उक्तम्। तथा चेत् विन्ध्यवीथि दक्षिणायने विन्ध्यः वीथि सञ्चारभूमिः सञ्चारमार्गः यस्य असौ विन्ध्यवीथि। दक्षिणायनं नाम सूर्यस्य दक्षिणागतिः, दक्षिणस्यां दिशि गमनकालः। प्लवङ्गमः इत्यस्य प्लवः इव आकाशसमुद्रे नौका इव गच्छति इत्यस्मात् प्लवङ्गमः सूर्यः इति। विन्ध्यवीथीप्लवङ्गमः इदं नाम अस्य स्तोत्रमन्त्रस्य ऋषिं भगवन्तम् अगस्त्यं च स्मारयति इति विशेषः। विन्ध्यवीथीप्लवङ्गमाय नमः अथवा विन्ध्यवीथिने नमः, प्लवङ्गमाय नमः इति। व्योमनाथस्तमोभेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथीप्लवङ्गमः। श्रीराम जय राम जय जय राम। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।